निरालोके लोके विमतकथकध्वान्तनिवहैः श्रियपत्याज्ञप्तो धरणिमवतीर्य अतिकृपया व्यतानिद्यो भाष्यद्युमणिमखिलज्ञानहृदये सजीयात् श्रीरामानुजमुनिः सजीयात् श्रीरामानुजमुनिवरात्मा फणिपतिः मुनिवरात्मा फणिपतिः। भाष्यं यस्य निशम्य लक्ष्मणमुनेः कौतूहलाद् भारती सूत्राणामिदमुत्तमं विवरणं निश्चित्यमानानुगं वागीशस्य निजप्रियाय निखिलान् वेदान् प्रदातु शुभां मूर्तिं स्वेन सदार्चितां समददात् यस्यै सजीयान्मुनिः। जीयान्मुनिः नृप उपरिचराख्यो व्यासमातामहो भूः विवरमुपगतोऽपि ह्यर्हणं सत्त्वतोक्तं व्यतनुतनियतं प्राग्जागृहीत्वं यतीन्द्र त्वरितमभिगमाद्यैः अर्चितुं वागधीशम्। शेषाद्रीश्वरपादपद्मयुगली कैङ्कर्यहेतो पुरा या घण्टा किल भक्तिनम्रमनसा पद्मासनेनार्पिता तत्तन्त्रपिशाचधूननकृते सङ्कल्पतः श्रीपतेः जातायै निगमान्तदेशिकमिषात् कस्यै चिदस्यै नमः कस्यै चिदस्यै नमः। जिह्वा सिंहासनाग्रस्फुटनटनतुरङ्गस्य मञ्जीरसिञ्जा स्पर्धा निर्धार्य वाचा निचय चुडकितप्रत्यनीकप्रचारः श्रीमान् रामानुजार्य प्रथिततममद श्रीललामार्कधामा नित्यं स्तुत्यन्तविद्यागुरुरिह जगतां भद्रवत्तां विधत्तां भद्रदत्तां विधत्तां संसाराटोपतापक्षपण निपुण वाग्धोरणी सारणी श्रीः वाणी सम्पूज्य पादादिम तुरगमगा मन्दुरानन्तराशिः संख्यातीत प्रबन्ध प्रशमित विमतातङ्क शङ्काकलङ्कः मूदा वेदान्तसूरिः दिशतु गुरुवरः सर्वतन्त्र स्वतन्त्रः।
पादारविन्दयुगलीनदचेतनाघ खेदापहारि करुणादिगुणाम्बुराशे मोदाय सर्वजगतां भवतान्नितान्तं वेदान्तदेशिकमणे तव सुप्रभातम् वैदुष्यद्यवलेपलेपपदवी सञ्चारदूरो गुरुः नित्यं गन्धवहोऽस्म्यहं तु तदितो भीतेन भाव्यं मया इत्थं मन्दगतिः सदा गतिरिह प्राभातिको वाद्यसौ श्रीमन्नागममौलिदेशिकमणे स्यात् सुप्रभातं तव सुप्रभातं तव सुप्रभातं तव तमोवश्यं नश्येत् प्रचुरमपि तत्तादृशगुरु प्रबोधे सञ्जाते न विषय इहास्तीति तमिमम् ऋणामर्थं सम्यक् प्रकटय यदि वा भ्रश्यति तमो विबुध्यस्व श्रीमन् निगममकुटी देशिकमणे विबुध्यस्व श्रीमन् निगममकुटी देशिकमणे नित्यं पूर्णकलः कदापि तमसा नैवाभिभूतो गुरुः युक्तास्य द्विजराजता मम पुनः नैवोचितानीदृशः इत्यस्तायाद्रिगृहागृहेषु नियतं लीनो ह्रिया चन्द्रमाः स्वामिन् श्रीकवितार्किकद्विपहरे स्यात् सुप्रभातं तव महाभेसत्मध्ये वितमसि गुरौ जाग्रतीदामो रुचीनामस्माकं कथमिह भवेत् सत्वमिति किं ह्रियां ग्लानिं भानि द्यविदधति सर्वाण्यशितरां जहीहि त्वं निद्रां कविकथक कण्ठीरवगुरो ते द्विजा विपुल शाखमहागमान्त निष्ठा प्रबोधमधिगम्य ऋतच्छलेन तत्त्वं परस्परमिव प्रतिबोधयन्ति श्रुत्यन्तदेशिकमणे तव सुप्रभातम् अन्तर्गतौ लसति धामनिधौ प्रकाशम् अत्यन्तमेत्य जगतां जनय प्रबोधं प्राचिप्रदेश इह भाति भवानी वै जग प्राचीनवाक् शिखरदेशिक जागृहीत्वम्
तेजस्वितां दधदुदारतमो विधूय निस्नेहभावमुपगम्य दशावसाने शान्तोऽद्यहन्त हरिपाद समर्पितात्मा दीपप्रसन्न इव जागृहि देशिकेन्द्रा दलितारविन्दनयनः सरो मुनिः दधदुज्ज्वलालिकमलाक्षि मालिका हरिदर्शनं समभिकाङ्क्षति स्फुटं प्रतिजागृहि श्रुतिशिरो गुरुत्तमा इदमभिगमोपादेनज्यमुखं परमार्हणं तुरगवदनं ज्योतिस्त्वत्तोऽधिगन्तुमपेक्षते तदिह समयप्राप्तो योगोपसंहरणोचितो भवतु भवतः सुप्रातं श्री त्रयीमकुटी गुरो इन्धेपयोगं कमलं प्रबुद्ध योगं प्रबुद्धो विनिवर्तयत्वं प्राप्तोऽद्य देवाभिगमस्य कालः श्रुत्यञ्चलाचार्यशिखामणेते गाढा विद्येव रात्रिः विगलति विशदज्ञानवद्भानुतेजः प्रोन्मील्यत्यब्जबन्धुः जलजनयनवरौ दृक्पथं याति मन्दम् आनन्दं याति सान्द्रं मुनिसमुदयवत्कोक लोकसमन्तात् भूयो वेदान्त विद्या गुरुवर भवतो दीप्रभा सुप्रभातम्। एते शुद्धाः विमलवसनाः सत्पवित्रोर्ध्वपुण्ड्राः सन्ध्याजप्यप्रमदहृदयाः वैष्णवास्त्वन्नियोज्याः त्वत्कैङ्कर्यप्रवणमतयः त्वत्प्रबोध प्रतीक्षाः सुप्रातन्ते निगममकुटी देशिकेदं दिनं स्यात्। निद्रानुभूतिशबलैरमलैकटाक्षैः विद्रावितार्तिभिरुपाश्रित लोकरक्षैः भद्राणि सर्वजगतां भगवन् विधातुं निद्रां विमुच्य निगमाञ्चल देशिकेन्द्रा। व्याकोचनेत्रनलिनं वदनह्रदन्ते लावण्यपूरभरितं ललितं विगाढुं काङ्क्षन्ति सर्वजनता नयनाळि मालाः कामं जहीहि कविवादि मृगेन्द्रनिद्रा। भाष्यादिगूढतम तत्त्वबुभुत्सयामि
श्रीब्रह्मतन्त्रयतिवर्य मुखामगान्तः क्लृप्ताह्निकासनियमाः प्रतिपालयन्ति त्वामागमान्त गुरुवर्य जहीहि शय्या। भवतापरिग्लपितां जनतामविता सविता विनताम्बुरुहाम् अवतात् कवितार्किकसिंहगुरुः कविता वनिता ललिता वसथौ। अगणीय महासुगुणाम्बुनिधिं प्रगुणात्मगुणार्यगणाभिनुतं सुगमान् निगमान् कलयन्तममुं निगमान्तगुरुं प्रणमाम्युषसि। सुदान्तं दुर्दान्तक्षपणनिपुणन्तं न तततेः अनन्तं वेदान्तं स्फुटमुपदिशन्तं करुणयं महान्तं श्रीमन्तं गुणनिधिमनन्तार्यतनयं प्रशान्तं मत्स्वान्तं श्रयतु निगमान्तार्यमुषसि। कलयामि सूरिवलयार्चितं कृपा निलयं वः कुवलयामृतद्युतिं भ्रममौघ्यदूरतरमौज्ज्वलीनिधिं श्रममौढ्यहृन्निगममौळि देशिकौ उपाश्रिताद्युपादपं कृपावनं प्रपावनं सुपाणिपादपल्लवं व्यपास्त सर्वपातकं विभावरीश भावित प्रभाननौ शुभासनौ सुभावनं विभावये त्रयीशिखाद्वयी गुरु। माधवाराधनं बोधनश्रीधनं साधुयूधौ यथोद्भेद निर्भेदनौ वादियुधानतं वेदवादस्फुरन् मोदमीडामहे वेद चूडागुरु। एते श्लोकैर्वलीकैः प्रगुणगुणगणं त्वां स्तुवन् त्वत्सपर्यां श्रीकृष्णब्रह्मतन्त्रादिमपद कलिजित् संयमी संयतात्मा वाञ्छेयत्तर्हि दिव्यत्तरणिघृणिगणप्रस्फुटाब्जच्छटान्तः माध्वी साध्वीभिरेनं स्नपय घनकृपापाङ्ग धाराभिरारात् माध्वी साध्वीभिरेनं स्नपय घन कृपापाङ्ग धाराभिरारात् माध्वी साध्वीभिरेनं स्नपय घन कृपापाङ्ग धाराभिरारात्
धाराभिरारात् धाराभिरारात् विजयतां गुरुपङ्क्तिशिखामणिः विजयतां यतिराजमतध्वजः विजयतां कवितार्किककेसरी विजयतां निगमान्त गुरुत्तमः विजयतां निगमान्त गुरुत्तमः विजयतां निगमान्त गुरुत्तमः